व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। पूर्वदिने तावत् आतोलोप इति च भूमास्थाकापाजहाति सांहलि इति सूत्रद्वय विषये विचारः सञ्जातः। अद्य नमांग योगे इति सूत्र विषये विचारः प्रवर्तते। नमांग योगे इति सूत्र विषये तावत् काशिकाकारः लिखति यत् मांग योगे लुंग लंग लृंग एतेषु परेषु यत् अड आगमः आट आगमश्च तौ न भवतः। अतएव मांग योगे लुंग लंग्रेषु यदुक्तं तन्न भवति। यदुक्तम् इत्युक्ते इतः पूर्वं सूत्रद्वयं वर्तते। लुंग लंग लृंग षडुदात्तः आड्जादीनाम् इति। तेन ये हलादयः धातवः सन्ति लुंग लंग लृंगषु परेषु तावत् तत्र अडागमः भवति। ये च धातवः अजादयः वर्तन्ते तेभ्यः पूर्वम् आट् इति आगमः भवति। इत्येव रूपेण पूर्वं कथितं वर्तते। अनेन सूत्रेण मांग योगे उभयोः अत्र अजादिषु तत्र आडागमस्य हलादिषु अडागमस्य च प्रयोगः न भवति इति एवं एतत् सूत्रस्य तात्पर्यम्। यदा अत्र प्रयोगः दत्तः वर्तते मा भवान् कार्षीत् अत्र क्री धातुः वर्तते अनिट् भवति अत्र अकार्षीत् इति रूपं जायते। किन्तु मा इत्यस्य प्रयोगात् अत्र अडागमः न भवति लुङ् लङ् षुडात्तः इति सूत्रेण। तेन मा भवान् कार्षीत् इत्येव। एवं मा भवान् हार्षीत् तत्र हिर्हरणे धातुः एतत् रूपं वर्तते। एवं मा स्म करोत् अत्र स्म इत्यस्यापि प्रयोगः वर्तते। तत्र म स्म उभयोः अत्र लङ् लकारस्य प्रयोगः वर्तते। तेन अकरोत् इत्यस्थाने करोत् इत्येव भवति। मा स्म हरत् अहरत् इति प्रयोगः भवति। अत्र स्म प्रयोगे अत्र लङ् लकारः स्मरुत्तरे लङ् च अतः लङ् लकारेऽपि तथैव भवति। मा भवान् ओहिष्ट मा भवान् ईहिष्ट अत्र ईह धातुः वर्तते। मा स्म भवान् ईहत ईहिष्ट इत्यत्र तु ईह धातुः वर्तते। अत्र लुङ् लकारः मा स्म भवान् ईहत इत्यत्र लङ् लकारः। मा भवान् तत्र ईक्षिष्ट मा स्म भवान् ईक्षत ईक्षिष्टात् इषु धातुः वर्तते। अत्र ईक्षिष्ट इत्युक्तं वर्तते। मा स्म भवान् ईक्षत इति जायते। तो अत्र एवं एते प्रयोगाः अत्र दर्शिताः वर्तन्ते। एतस्मिन् विषये तत्र ईक्षदर्शने धातु क्षम्यताम् तत्र पूर्वम् ईह चेष्टायाम् अत्र ईह ईक्षदर्शने धातु अत्र वर्तते। एवं अत्र प्रयोगाः उदाहरणत्वेन अत्र प्रदर्शिताः वर्तन्ते। वयं तावत् भाष्यग्रन्थं पश्यामः एतद्विषये। भाष्ये
कीदृशः विचारः अत्र वर्तते। भाष्ये तावत् प्रथमः एव अयं प्रश्नः जायते, कस्य अयं प्रतिषेधः। यतोहि प्रतिषेध्यस्य चर्चा नास्ति। कस्य प्रतिषेधं विदधाति इदं सूत्रम्, सूत्रे नास्ति। एतस्मिन् सूत्रे उपरि यानि तत्र सूत्रद्वये आड्जादीनाम् एवं लुङ्लङ्षुदात्तः आड्जादीनां छन्दसि परेपि यव्यवहिते च एवं तत्र विचारः तत्र वर्तते। अत्र कस्यायं प्रतिषेधः इत्येव प्रश्नः वर्तते। तस्य समाधानं भवति आटः प्राप्नोति, आटः प्राप्तिर्भवति, तस्य प्रतिषेधः वक्तव्यः। अटोपि तु इष्यते, अडागमस्य प्राप्तिः वर्तते। आड्जादीन इत्यस्य आडागमस्य प्राप्तिः, लुङ्लङ्षुदात्तः इति सूत्रेण अडागमस्य च प्राप्तिः वर्तते। तत्र उभयोः अनयोः अडाटोः ग्रहणम् अत्र वर्तते। अतएव अत्र आटः प्राप्नोति अटोपि तु इष्यते, तत्तर्हि अटो ग्रहणं कर्तव्यम्, अटः ग्रहणं करणीयं वर्तते। अत्र विचारः प्रवर्तते यत् कस्यायं प्रतिषेधः इति प्रतीकमादाय कैयटः कथयति यत् यदि द्वयोरपि अडाटोः इहानुवृत्त्या प्रतिषेधः ततः अजादीनाम् अडपि प्राप्नोति। यदा उभयोः प्रतिषेधः वर्तते तर्हि अजादीनाम् अडागमस्य प्राप्तिर्भवति तद्रीत्या तु। अथ आनन्तर्यात् आटः प्रतिषेधः तथा सति मांग योगे अनिष्यमाणः अपि अट प्राप्नोति। अत्र एतस्य समाधानं करणीयम् इति प्रश्नः जागर्ति। तत्र उच्यते अथ आनन्तर्यात् आटः प्रतिषेधः तथा सति मांग योगे अनिष्यमाणोऽपि अट प्राप्नोति इति मत्वा अत्र प्रश्नः। तद्विषयत्र यत् उक्तं तर्हि अटः ग्रहणं कर्तव्यं, तद्विषये भाष्यकारः कथयति यत् न कर्तव्यम्, आवश्यकता नास्ति अटः ग्रहणस्य। कथमिति प्रकृतम् अनुवर्तते। प्रश्नः भवति कस्मात् प्रकृतात् अनुवर्तते। उच्यते लुङ् लङ् लृङ् षुडुदात्तः इत्यत्र अट् इत्युक्तं वर्तते, तस्य अनुवृत्तिरत्र स्यात्। प्रश्नः भवति यदि अटः अनुवृत्तिर्भवितुमर्हति लुङ् लङ् षुडुदात्तः इति सूत्रेण, तर्हि आड्जादीनाम् इत्यस्मात् आट् इत्यस्यापि अनुवृत्तिः भवितुमर्हति। तेन आड्जादीन इत्यत्र अट् इति प्राप्नुयात्, आट् अपि प्राप्नुयात्। तस्य समाधानं कथं करणीयम् इति प्रश्नः जागर्ति। तद्विषये तत्र तावत् अग्रे उच्यते यत् अस्तु तर्हि अस्तु अटिकृते पुनः आट् भविष्यति, अर्थात् अटिकृते पुनः आट् भविष्यति। यदा तथा उच्यते तर्हि अट् पुनः पूर्वम् अट् क्रियते अनन्तरम् आट् क्रियते। इहापि तर्हि अटिकृते पुनः आट् प्राप्नोति अकारशीत् अहार्षित् इत्यत्रापि तो उभयोः स्थितिः वर्तते। अत्र इहापि इति प्रतीकमादाय नागेशः कैयटः नागेशः उभौ अपि किञ्चित् कथयतः। तत्र पूर्वं कैयटः किं कथयति? कैयटः कथयति ननु च आटिकर्तव्ये अटः सिद्धत्वात् अजादित्वाभावः। यद्यपि शास्त्रापेक्षया असिद्धत्वं तथापि प्रयोजन रूपम् आश्रित्य च उद्यते। यथोक्तं मार्थादि दाद्यर्थानाम् इति। परिहारात् सद्भावात् असिद्धत्वं न
उक्तम वर्तते। अत्र इत्थम् अत्र विचारणीयः विषयः वर्तते। यतोहि यदा अटिकृते आटः प्रवृत्तिः भवितुम् अर्हति तर्हि आटिकर्तव्ये अटः असिद्धत्वात् अजादित्वाभावः अथ आट् न भविष्यति। यद्यपि कश्चन एव ब्रूते तद्विषये अत्र कैयटः समादधाति। यद्यपि शास्त्रापेक्षा असिद्धत्वं तथा प्रयोग रूपम् आश्रित्य चोद्यते तो प्रयोगस्तथैव भवति इति कृत्वा तथा भवितुम् अर्हति। यथोक्तं मार्थादीदाद्यर्थानाम् इति परिहान्तर सद्भावात् अत्र असिद्धत्वं न कथितं वर्तते। अत्र भाष्यकारस्य वार्तिककारस्य तत्र विषये अथ च कैयटस्य विषये यत् उक्तं वर्तते कैयटेन यत्र यथोक्तं तत्र मार्थादीदाद्यर्थानाम् इति यत् उक्तं वर्तते तद्विषये अत्र किञ्चित् उच्यते। अत्र कैयटः नागेशः कथयति अदुसो मात् इत्यत्र तत्र हि इत्वादीनाम् असिद्धत्वात् प्रगृह्यत्वाभावेन अयादि प्रसंगः भवति। अर्थात् घु तत्र क्षम्यताम् तत्र एतद् विषये उक्तम् अस्ति यत् अत्र किं भवति तत्र हित्वादीनाम् असिद्धत्वात् प्रगृह्यत्वाभावेन अयादि प्रसंगे नोदितेयं परिहारः। नोदिते इयं परिहारः एतत् परिहारः न कथितः वर्तते। तो एवं अत्र अग्रे विचारं कुर्वन् अत्र नागेशः कथयति यत् मार्थः स्थानी म शब्देन उक्त्वा ईदुदर्थस्य ईदुदेश शब्देन कथितः प्रकृतेऽपि अजादीनाम् इत्यस्य अजादि प्रयोग रूपाणाम् इत्यर्थे प्रयोग रूपं न शास्त्रीयमिति तात्पर्यं ननु मा भूत नाभूत तत्र सिद्धत्वम् इह तु अजादे रंगस्य इति शास्त्रीयमेव रूपं गृह्यते इति असिद्धत्वं भवत्येव इति उक्त्वा एवं विचारः सञ्जातः। अत्र अग्रे भाष्यकारः कथयति अकारशीत् आहारशीत् इति पुनः आट् प्राप्नोति इति विषये तदा उच्यते अड्वचनान्न भविष्यति। यतोहि अट्वचनं वर्तते अड्वचन सामर्थ्यात् तत्र न भवति। इहापि तर्हि अड्वचन सामर्थ्यात् ऐहिष्ट ऐक्षिष्ट इत्यत्र न स्यात्। अटिकृते आट् न भविष्यति तदा उच्यते आड्वचनात् भविष्यति। अर्थात् यद्यपि किमपि सूत्रं बाधक रूपेण नास्ति अजादिषु धातुष्वपि तत्र लुङ् श्रृदात्तः इत्यनेन अडागमस्य प्राप्तिः वर्तते हलादि धातुवत्। आडजादीनाम् इति सूत्रं तु अजादीनाम् इति सम्यक्तया ब्रवीतेन हि अत्र अपवादत्वात् तत्र अडागमं प्रवाद्य आडजादीन इति सूत्रस्य आडागमस्य स्थितिर्भवति इति समाधानम् अत्र दत्तं वर्तते। अतएव अड्वचनात् भविष्यति इत्युक्तं वर्तते। एवं अत्र विचारः समागतः वर्तते। आड्वचनात् भविष्यति इत्यत्रापि कैयटस्य किञ्चित् कथनं वर्तते। यदि आट् न स्यात् तद् विधानम् अनर्थकं स्यात्। कश्चन कथयति यद् विकल्पित्वाभावात् अडाटो रड् भावे अट् कर्तव्यः इति अटि सति न प्राप्नोति। उच्यते नैष दोषः उत्तरार्थेन नान्तरीयकोपस्थानेन प्रवृत्तेनापि अटा बाधितुम् आटः अशक्यत्वात्। अर्थात् अत्र आटः बाधितुम् अशक्यत्वात् अर्थात् तस्य बाधनं न भवितुमर्हति। अथवा संदिग्ध प्रवृत्तिः अडागमः असंदिग्ध प्रवृत्ति आटा
बाध्यते इत्येव वाक्यार्थः। यथा अन्यत्रोक्तम् अन्यवचनात् चकारात् प्रकृत्यपवादो वा यथोत्सर्गेण प्रश्ननियमः तादृशः अन्यः एवं भूतः नास्ति। तथापि अत्र यदुक्तं कैयटेन नागेशेन तत् तर्कसंगतत्वात् शोभनं वर्तते अथवा इति कथनमपि एतस्य उचितमस्ति। अग्रे तावत् पुनः अत्र आक्षेपः भवति, इहापि तर्हि आड् वचनात् प्राप्नोति अकारशीत् अहारशीत्। अत्रापि आटः प्रवृत्तिः स्यात्, अटं प्रबाध्य इति कश्चन ब्रूते। तद्विषये अत्र भाष्यकारः कथयति, अकृते अटि यः अजादिः इत्येवं विज्ञास्यते। अकृते अटि, अटि अकृते, यः यः अजादिः अर्थात आड्जादीनाम् इत्युक्तं वर्तते इत्येव विज्ञास्यते। तत्र उक्तते किं वक्तव्यमेतत् उच्यते नहि वक्तव्यं, नहि। कथम् अनुच्यमानं गच्छते, यदा कथनं न भवति तर्हि समाधानं कथं स्यात्। उच्यते अत्र अड् वचन सामर्थ्यात्, अड् वचन सामर्थ्यात्, अड् ग्रहण सामर्थ्यात् अड् विधीयते। यदि अट् कृते अपि चोदना, तो यद्यपि अटि कृतेपि, अकृते अटि, अकृतेपि अटि, यदि अत्र यदि कृते अटि यो अजादिः तत्र स्यात्, अटि कृते यः अजादिः तत्र स्यात्, अड्वचनम् अनर्थकं स्यात्, तर्हि किं करणीयम्। अत्र एतस्मिन् विषये अत्र समाधानं वदति। प्रथमं समाधानम् उपदेश इति वर्तते। उपदेशे यः अजादिः तस्य आडागमः भवति इति अथवा इत्यादिना कश्चन प्रभूते। अथवा इति अपरः वदति अर्धातुके, तत्र अर्धातुके उपदेशे, उपदेशे यः अजादिः वर्तते धातुः तत्र आडागमः भवति। अथवा आर्धातुके इति वर्तते, आर्धातुके परे यः आड्जादिः तस्य तत्र विषये अत्र समाधानं दत्तं वर्तते। अथवा लुङ् लिङ्गीति द्विलकारकः निर्देशः, लुङ्गादिषु लकारादिषु यो अजादिः, लुङ्गादिषु अर्थात् लुङ् लङ् लृङ् एषु त्रिषु लकारादिषु यो अजादिः, यः लकार अजादिः वर्तते। एवं एतस्मिन् विषये विचारः जायते। अत्र तावत् लुङ् लङ् लृङ् षुडुदात्तः इत्यनेन द्विकारलिखि निर्देशसत्वात् एक, तो अत्र लुङ् लङ् इति द्विलकारकः निर्देशः लुङ्गादिषु लकारादिषु यः अजादिः, लुङ्गादिषु लकारादिषु यः अजादिः तस्य अत्र इडागमः भवतु, अन्यस्य न भवतु इत्यर्थः तात्पर्यं वर्तते। अग्रे तावत् अत्र पुनः विचारः प्रवर्तते। सर्वथा ऐज्यत औप्यत इति न सिद्ध्यति। तत्र ऐज्यत इति एवं औप्यत इति न सिद्ध्यति। यतोहि ऐज्यत इत्यत्र यज धातुः वर्तते, औप्यति इत्यत्र वप धातुः वर्तते। यदा कर्मणि लकारः भवति तदा लङ् लकारे यज धातोः तप्रत्यये तत्र तस्याम् अवस्थायाम् अत्र संप्रसारणे पूर्वरूपे च कृते सति इज त इति भवति। तत्र यकि सति
ईज यत इति भवति। अत्र आड्जादिनम् इति आडागमे आटस्य वृद्धौ सत्याम् ऐज्यति इति रूपं जायते। एवमेव औप्यत इत्यस्यापि तथैव स्थितिः वर्तते। अत्र वप धातुः तस्मात् यत् प्रत्ययः तो एवं अत्र अजादित्वम् अत्र नास्ति। उपदेशे तो यज धातुः वप धातुः वर्तते। तर्हि कथम् अत्रापि अनयोः सिद्धिः कथं भवितुमर्हेत्? तर्हि किं करणीयम् अत्र? एवं तर्हि अजादीनाम् अटा सिद्धम्। अजादीनाम् अटैव सिद्धम् नार्थः आटा, अर्थात् आड् आगमस्य आवश्यकता नास्ति, अट इत्यनेनैव स्यात्। कथं तर्हि? उच्यते वृद्ध्यर्थम् आड् वक्तव्यः। तत्र वृद्धौ सत्यां तत्र आट् भवति। वृद्ध्यर्थम् इति चेत् अटः, तदवते अटो वृद्धिं वक्ष्यामि। अटश्च इति स्यात्। आटश्च इति सूत्रं वर्तते, तद् अटस्य इति भवतु नाम। तेनापि वृद्धिः स्यात्। यदि चेत् अटः अटो वृद्धिं वक्ष्यामि। यही तर्हि अटो वृद्धिरुच्यते। अस्वपो हसति इत्यत्र, अस्वपो हसति इत्यत्रापि रोह उत्वे कृते अत्रापि वृद्धि प्राप्नुयात्। अस्वपो इत्यत्र, अतः स्वप धातुः लङ् लकारः सिप् प्रत्ययः कार्य गावलयोः। तो अत्र विषये उच्यते यत् अत्र अस्वपि इति अस्वपः हसति। अत्र स्वप धातोः लङ् लकारः सिप् प्रत्ययः अट् गार्ग्य गावलयोः इत्यत्र अट् भवति। तेन अत्र अस्वपः इति रूपं जायते। अट् प्रत्ययः भवति, शपः लुग् भवति। सकारस्य रुत्वे विसर्गः च उत्वे कृते सति तादृश गुण विशिष्टम् अत्र स्वरूपं भवति एतस्य। तेन अस्वपस् हसति इत्यत्र सकारस्य रुत्वे हश्च इत्युक्ते अस्वपो हसति इति भवति। एतत् अत्र तो एवं अत्र अग्रे किं जायते? अत्र तु अस्वपो हसति इति उक्तं वर्तते। धातौ वृद्धिमटः स्मरेत् अत्र उच्यते। धातौ अटः वृद्धिं वक्ष्यामि। धातु परे अटः वृद्धिं वक्ष्यामि। प्रश्नः भवति तर्हि धातुग्रहणं कर्तव्यं स्यात्? तत्र उच्यते न कर्तव्यं, धातुग्रहणस्य आवश्यकता नास्ति। तर्हि कथं स्यात्? अटोः तो एवं अत्र विचारः जायते। प्रश्नः भवति, भवान् कथयति धातौ अटः वृद्धिं वक्ष्यामि, तर्हि अस्याम् अवस्थायां किं सूत्रे धातुग्रहणं करणीयं वा? तर्हि धातुग्रहणं कर्तव्यम्? उच्यते न कर्तव्यम्। तर्हि कथं समाधानम् एतस्य भवितुमर्हति? तद्विषये उच्यते अत्र योग विभागः करिष्यते। आटस्य इति सूत्रे योग विभागः करिष्यते। अटः अचि वृद्धिर्भवति। अटः इति प्रथमः योगः, ततः अचि इति वृद्धिर्भवति। अचि परे वृद्धिर्भवति। तो एवं तद्विषये उच्यते यतोहि आटश्च इत्यस्य अनन्तरम् उपसर्गाद् धातौ इति सूत्रं वर्तते वृद्धिविधायकम्। तो अटः इत्यस्य अनन्तरम् उपसर्गाद्रिति इति तत्र किं नाम द्वितीयः योगः भवति। तो उपसर्गात् रिति परे वृद्धिरेकादेशः स्यात् एव सूत्रं चलति। तो एवं एतद्विषये उक्तम्। अनन्तरं तत्र धातौ इति यत्
पदम वर्तते एतस्य अटः इत्यत्रापि संबंधः उपसर्गादृत इत्यत्रापि संबंधः। अतएव भाष्यकार कहते यदि ततोः धातौ धातौ इति उभयोः विशेष उभयोः से शेषाणां विशेषणं धातौ परे तत्रुच्यते यह तर्हि आटीत आशीत अतो गुणे इति पररूपं प्राप्नोति। अतो गुणे पररूपं स्यात्। एवं अत्र विचारः जायते उभयोः अत्र सम्बन्धः भवति। तदा उच्यते एवं उच्यते तर्हि ये तर्हि आटीत आशीत अतो गुण इति पररूपं प्राप्नोति अ इति सति। तदा उच्यते पररूपं गुणे नाटः आटो नेति वक्ष्यामि। आटः गुणः न भवति इति वक्ष्यामि। तो एवं अग्रे तावत् उच्यते एतद्विषये यत् उच्यते आटीत आशीत इत्यत्र गुणो पररूपं प्राप्नुयात्। पररूपं गुणे नाटः आटः न इति वक्ष्यामि। गुणे परे अटः पररूपं न भवति इत्येव रूपेण तत्र कल्प्यते। प्रश्नः भवति तत्तर्हि वक्तव्यम् एतत् पृथग्वार्तिकं वाक्यं। यतो हि वैयाकरणाः एकमात्रा लाघवेनापि तत्र अतीव प्रसन्नताम् अनुभवन्ति। यतैव तत्र एकमात्रा लाघवेन पुत्रोत्समं मन्यन्ते वैयाकरणाः इत्युक्तिः वर्तते। तथापि अत्र एतद्विषये प्रश्नः जातः आटो नेति वक्ष्यामि इति वाक्यस्य परिकल्पना न करणीया। न तत्तर्हि वक्तव्यं न वक्तव्यम्। ओमांगो रुसि तत्समम् यद्यपि एतत् उच्यते अथ वै तर्हि उसी ओ उसी उस्योम उस्योम उस्योमं श्वाटः प्रतिषेधश्चोदितः स न वक्तव्यो भवति। यद्यपि उच्यते तो अथ वै तर्हि उसी ओम अंश उस परे ओम परे एवं अंग परे यह पररूपः यत् पररूपम् अत्र कथितं तत्र आटः प्रतिषेधश्चोदितः अर्थात् अटः तत्र पररूपं न भवति। स न वक्तव्यो भवति। तस्य कथनस्य आवश्यकता इति अपरः लाभः अत्र वर्तते। कश्चन अत्र एतद्विषये पुनः चिन्तयति छन्दोर्थं तर्हि आट् वक्तव्यः। छन्दोर्थम् अर्थात् वेद विषय तत्र आटः वक्तव्यः। आरैगु कृष्णा त्रित एनमायुनुक ब्रह्मज्ञानं प्रथमं पुरस्ताद् विसीमतः सुरचोभेन आवः। तो एवं यह अत्र विचारः आयातः यत आडग्रहणम् आरुगै कृष्णा त्रित एवमायुनक ब्रह्मज्ञानं प्रथमं पुरस्ताद् विसीमतः सुरचोभेन आवः अत्र विशेषणार्थं वर्तते। यतो हि अत्र ऋक् इति वर्तते तत्र आरैगु इति आरुगि कृष्णः आयुनक इत्यत्र आपि तथैव ब्रह्मज्ञानं प्रथमं पुरस्ताद् विसीमतः सुरुचोभ्येन आवः इत्यत्र आवः इति तत्र न वक्तव्यम्। अवधात्वा आवः इति तत्रोच्यते छन्दोर्थं बहुलं दीर्घः। छन्दसि दीर्घः बहुलं दृश्यते। कथं यथा पूरुषः अत्र पुरुषः इत्यत्र पुरुषः नारकः इत्यत्र नरकः रूपेण तेषां या प्रसिद्धिः अत्र वर्तते तया रीत्या अत्र विचारः अग्रे प्रवर्तते। अतः उच्यते अत्र
छंदसि दीर्घः छंदोर्थम बहुलम दीर्घः छंदोर्थम अत्र बहुलम दीर्घः भवति यथा पूरुषः नारकः इति। एवं तर्हि आयन आसन अत्र आयन इति इण् धातोः आसन इत्यत्र अस् धातोः आयन अस्त्योः यणलोपयोः कृतयोः अनजादित्वात् अत्र वृद्धिर्न स्यात् इत्युच्यते। तदा उच्यते इणस्त्योरन्तरङ्गतः अर्थात अंतरंगत्वात् तत्र वृद्धिर्भविष्यति। तस्मान्नार्थः आट् ग्रहणे अतः आट् ग्रहण से आवश्यकता नास्ति। एवं रीत्या आड्जादीनाम् इत्यस्मिन् सूत्रे यत् आटः ग्रहणम् अत्र कृतं वर्तते तस्य आवश्यकता नास्ति इत्येवं रूपेण तस्य प्रत्याख्यानम् अत्र विहितं भगवता भाष्यकारेण तस्मान्नार्थः आट् ग्रहणेन इति। अत्र विषये कैयटः नागेशः उभयोः ग्रन्थयोः विचारः अत्र करणीयः। किमत्र अनयोः सम्मतिः वर्तते तत्र तावत् अन्तरङ्गत्वात् इति अन्तरङ्गतात् वृद्धिर्भविष्यति इति विषये कैयटः कथयति। किं कथयति? यणलोपौ हि बहिरङ्गौ वृद्धौ कृतायाम् इणो यण् एहि इति योग विभागाश्रयणात् यणः अभावः रूपाश्रयत्वात् अन्तादिवद्भावः अत्र न भवितुमर्हति तादरूप्यस्य अतिदेशस्य अभावात् संसोरलोपः इति तपरकरणात् लोपाभावः एतच्च वारणादांगम बलीयः इति अनाश्रित्य अत्र कथितं वर्तते। तदाश्रयी वृद्धिं बाधित्वा यणलोपां तत्र यणलोपौ स्याताम्। अटासिद्धे आडवचनेन वचनमेव ज्ञापकम् अन्ये वर्णयन्ति। अटासिद्धे आडवचनमेव ज्ञापकम् इति अन्ये वदन्ति। अन्ये वर्णयन्ति भवत्येषा परिभाषा वारणादांगम बलीयः इति। तस्यां हि सत्यां यणलोपयोः वृद्धिं बाधित्वा प्रवृत्तयोः आयन आसन इति न स्यात् इत्यस्मात् अत्र आट् विधीयते। तो एवं रीत्या आटः अत्र समर्थनं विधाय तस्य प्रत्याख्यानमत्र न स्वीकरोति कैयटः इति अत्र विचार्यते। एवमेव अत्र नागेषुपि किञ्चित् कथयति। यतो हि अत्र कैयटस्य यत् कथनं वर्तते यत् अत्र अनाश्रित्य अत्र उक्तं वर्तते। कुत्र अनाश्रित्य उक्तम् अस्ति? यत् अत्र अनाश्रित्य अत्र कथनं वर्तते एतच्च वर्णादांगम बलीयः इत्यनाश्रित्य इति कथनं वर्तते नागेश कैयटस्य। तद उच्यते लक्ष्यानुसारात् अनाश्रयणम् अयुपत् प्राप्तिर्वा अर्थात लक्ष्यानुसारात् आश्रयणं भवति। कस्य आश्रयणं भवतु कस्य आश्रयणं न भवतु एतद् विषये लक्ष्यम् अत्र मुख्यतया स्वीक्रियते। अपि च अट् आट् अनयोः एक कालावच्छेदेन प्राप्तिर्न भवति अपितु अयुगपत् तत्र पृथक् पृथक् प्राप्तिर्भवति। अतएव अयुगपत् प्राप्तेर्वा इंगस्तु अध्ययिषाताम् इत्यादेः लोके अनभिधानम्। अध्ययिषाताम् अध्यय्यताम् क्षमताम् अध्यय्यताम् इंग अध्ययन इति धातोः अध्यय्यताम् इत्यादेः तत्र लोके अनभिधानं वर्तते। लोके तस्य प्रयोगः न भवति। पक्षयोः फलभेदापत्तेः
इति कथितं वर्तते। अत्र एतस्य निरूपणम् इङ् धातोः विषये शब्देन्दुशेखरे अत्र प्रतिपादितम् इति नागेशः वदति। तदरीत्यापि अत्र एतस्य खण्डनं न भवति, अर्थात् अट् आटोः अत्र आटः प्रत्याख्यानं भवति इति विषयं न स्वीकरोति नागेशोऽपि। इत्थं यद्यपि तस्य प्रदर्शनं कृतम् अत्र वर्तते, तथा वारणादाङ्गं बलीयः इति नियमस्य आश्रित्य अत्र पृथक् पृथक्तया एव तेषां स्वरूपम् अत्र आवश्यकं वर्तते। वर्णादाङ्गं बलीयः इति नियमम् आदायैव अत्र यणलोपं तस्यां सत्यां यणलोपयोः वृद्धिं बाधित्वा प्रवृत्तयोः आयन आसन इति न स्यात्, तस्मात् आट् इत्यस्य विधानम् आवश्यकं वर्तते इत्युक्तम्। अतएव एषा कारिकापि कथिता वर्तते। या कारिका पूर्वं वार्तिकरूपेण उदीरिता। अजादीनाम् अटासिद्धं वृद्धित्यं चेत् इति चेत् अटः अस्वपो हसति इत्यत्र धातो वृद्धिमटः स्मरेत्। पौरूपं गुणेनाट् ओमांगो रुसि तत्समं छन्दोर्थं बहुलं दीर्घं इणस्त्योन्तरङ्गतः। एतस्य सर्वस्य व्याख्यानं पूर्वं जातं। तो एवं रूपेण अत्र चिन्तनम् एतस्य सूत्रस्य विषये वर्तते। अग्रे तावत् सूत्रमस्ति अचि श्नु धातु भ्रुवां व्योर्यङ्वङ्गौ इति सूत्रं वर्तते। तद्विषये किञ्चित् वक्ष्यामः। अत्र तावत् कथयति काशिकाकारः। सः कथयति यत् श्नु प्रत्ययान्तस्य अङ्गस्य धातोः इवर्णो वर्णान्तस्य भ्रू इत्येतस्य च इयङ् उवङ् एत् इत्येतौ आदेशौ भवतः अजादौ प्रत्यये परतः। अर्थात श्नु प्रत्ययान्तः यः शब्दः, यथा श्नुवन्ति इति भवति, श्नु प्रत्ययान्तः शब्दः। एवं इवर्णान्तः उवर्णान्तः धातुः यः भवति अङ्गस्य धातोः उष्णु प्रत्ययान्तस्य अङ्गस्य धातोः इवर्ण उवर्णान्तस्य उवर्णान्तस्य धातोः भ्रू इत्येतस्य च अत्र इयङ् उवङ् अर्थात् तत्र इवर्णान्तस्य धातोः इयङ् भवति, उवर्णान्तस्य धातोः श्नु प्रत्ययान्तस्य अङ्गस्य भ्रू इत्येतस्य उवङ् भवति इत्यरूपेण अत्र चिन्तितं वर्तते। कथमिति अजादौ प्रत्यये परतः। यथा आप्नुवन्ति इत्यत्र अन्ति इति परे अकारे परे आप्नु घटकस्य उकारस्य श्नु इत्यस्य अत्र उवङ् भवति। एवं राध्नुवन्ति इत्यत्र शक्नुवन्ति इति धातुः अत्र चिक्षीतु हि अत्र क्षय इति धातुः भवति। चिक्षयतुः इत्यत्र चिक्षीयतुः क्षी धातुः अत्र अतुस् प्रत्यये द्वित्वादिकारे कृते सति चिक्षी अतुस् अत्र इयङ् भवति, तेन चिक्षीयतुः चिक्षीयुः। लुलुवतुः लुलुः तत्र उकारान्तः धातुः अत्र लुञ् छेदने धातुः। अत्रापि लिट् लकारे अतुस् प्रत्यये लुलुवतुः, तो लुलुवतुः इति भवति, लुलवतुः इति न भवति, गुणादिकार्यं न भवति, लुलुः इति भवति। एवं नी धातुः नी नियौ निया इत्यत्र लुः लुवौ लुवः भ्रुः भ्रुवौ भवः एतेवं भूताः सर्वे प्रयोगाः अत्र दत्ताः सन्ति। अचि इति किम् अर्थात् अचि परे भवति। आप्नुयात् शक्नुयात् राध्नुयात् अत्र न भवति, यतोहि अत्र अजादि प्रत्ययः नास्ति। अजादि प्रत्यय अजादि इति कथनाभावे अत्रापि उवङ् स्यात् इति कथनस्य आशयः। श्नु धातु भ्रुवाम् इत्यस्य कथनस्य किं तात्पर्यं वर्तते? यतो श्नु प्रत्ययान्तस्य धातुर्भ्रुवौ इत्यस्य इति कथनस्य का आशयः? तेन लक्ष्मै बद्ध्वै अत्र न भवेत् एतदर्थम् एतदुक्तं वर्तते। व्योरिति किम् अर्थात् इकारस्य उकारस्य भवति चेत् उकारस्य इकारस्य कथं तर्हि अचः प्रसङ्गः स्यात्। तेन चक्रि अतुस् अचक्रि उस् अत्रापि इयङ् प्रसङ्गः स्यात् इत्येतदर्थम् अत्र उक्तं वर्तते। इङौ वङ्भां गुणवृद्धौ वृद्धि भवतो विप्रतिषेधेन। इङौ वाग्भ्यां गुणवृद्धि भवतः विप्रतिषेधेन। यथा चयनं चायकः लवनं लावकः
तो यों भाग्याम गुण वृद्धि भवतः विप्रसेद। अत्र यथा अत्र ची अन ची अक लू अन लू अक अत्र वर्तते। अत्र ची अन ची लू अन इत्यत्र गुणस्य प्राप्तिः वर्तते। ची अक लू अक इत्यत्र वृद्धेः प्राप्तिः वर्तते। तर्हि अत्र परत्वात् इयम् उवङ् इत्यनयोः बाधनं विधाय अत्र गुणवृद्धि भवतः इति अतीव उत्तमं वर्तते। इयम् उवङ् प्रकरणे तन्वादीनां छन्दसि बहुलोपसंख्यानं कर्तव्यम्। तन्वादी तेन तन्वं पुषेम तन्वं पुषेम विश्वं पुषेम विशुवं पुषेम स्वर्गे लोकः सुवर्गे लोकः अत्र तत्र विकल्पेन उवङ् भवति। एवं त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे त्र्यम्बक इत्यत्रापि इयङ् आदेशः वैकल्पिकः वर्तते। तेन त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे इति रूपद्वयम् अत्र भवति। तो इत्थम् एतस्य सूत्रस्य विषये विचारः अत्र समागतः। अत्र भाष्यकारोऽपि इमम् एतदेव वार्तिकम् उत्थाय एतस्य व्याख्यानं कृतवान्। इयङादि प्रकरणे तन्वादीनां छन्दसि बहुलम् इयङादि प्रकरणे तन्वादीनां छन्दसि तावत् बहुलम् संख्यानम् अर्थात् बाहुल्यतया अत्र उवङ् भवति। तेन विकल्पेनापि भवति। यतो क्वचित् प्रवृत्ति क्वचित् तत्प्रवृत्ति क्वचित् विभाषा। तो विभाषा प्रवृत्ति अत्र दर्शिता वर्तते। तन्वं पुषेम तन्वं पुषेम विश्वं पुषेम विश्वं पश्य विश्वं पश्य स्वर्गं लोकं सुवर्गं लोकं त्र्यम्बकं यजामहे त्र्यम्बकं यजामहे इत्युक्तं वर्तते। अत्र एतस्मिन् विषये वाच्छन्दस् इत्यधिकारात् अत्र अमिपूर्वत्वाभावात् यणादेशः प्राप्नोति तत्प्रबाध्य अत्र भवति तनु अम् इत्यवस्थायाम्। अधातुत्वात् अप्राप्तः उमङ् अत्र विधीयते। एवं विश्वं तत्र विसूते इति सत्सु द्विष इति सूत्रेण अत्र किप् प्रत्ययः वर्तते। अत्र नित्यम् ओसुपि इति सूत्रेण यणः प्राप्ति यत्र आसीत् तं प्रबाध्य पक्षे उवङ् भवति। तेन विश्वं विशुवम् इति रूपत्वम्। सुवर्गम् इत्यत्रापि वर्ग शब्दः अधातुत्वात् अनगत्वात् अत्र उमङ्गः प्राप्तिरेव नास्ति। अतएव क्वचित् अन्यदेव इत्यनेन सुवर्णं स्वर्णं स्वर्गम् इति अत्र उक्तं वर्तते। तो इत्थम् एतत् सूत्रस्य विषये विचारः सञ्जातः। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।